ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ दशमोऽध्याय। श्रीशुकवाच इन्द्रमेवं समादिश्य भगवान् विश्वभावनः पश्यतामनिमेषाणां तत्रैवान्तर्दधे हरि तथा व्याचदो देवे ऋषिराथर्वणो महान् मोदमान वाचेदं प्रसन्निव भारत अपि वृन्दारकायूयं न जानीत शरीरिणां संस्थायां यस्त्वविद्रोहो दुष्यश्चेतनापः जिजीविषूणां जीवानाम् आत्मा प्रेष्ठहेप्सतः क उत्सहेत तं दातुं वीक्षमाणाय विष्णवे देवावचो किं नु तद्दुस्तजं ब्रह्मन् पुंसां भूतानुकम्पिनां भवद्वधानां महता पुण्यश्लोकेड्यकर्मणां ननु स्वार्थपरलोको न वेदोपरसङ्कटम् यदि वेदन याचेत नेति नाह यदीश्वरः श्रीर्षुवाच धर्मावह श्रोतुकामेन यूयं मे प्रत्युदारता एष वह प्रियमात्मानं त्यजन्तं सन्त्यजाम्यहं यो ध्रुवेणात्मना नाथा न धर्मं न यशपमान् इहेत भूतदया सशोच्यः स्थावरैरपि एतावानभ्यो धर्म पुण्यश्लोकैरुपासत यो भूतशोकहर्षाभ्याम् आत्मा शोचति हर्षति अहो दैन्यमहो कष्टं पारक्येक्षणभङ्गुरे यन्योपकुर्यादस्वार्थिर्मत्य स्वज्ञातिविग्रहे श्रीशुकवाच एवं कृतव्यवशतो दध्याङ्गथार्वणस्तनोमा परे भगवती ब्रह्मण्यात्मानं संयञ्जो यथाक्षासमनोबुद्धिस्त्वद्रिग्ध्वस्तबन्धन आस्यत परमं योगं न देहं बुधे गतम् अथेन्द्रो वज्रमुद्यम्य निर्मितं विश्वकर्मणा मुनेः शक्तिभिरुत्सिक्तो भगवत्तेजसान्विता वृतो देवगणे सर्वैर्गजेन्द्रोपर्यशोभत स्तूयमानो मुनगणैर्षयस्त्रैलोक्यं हर्षयन्नव वृत्रमभ्यद्रवत्सेतुर्मसुरानीकयूथपे पर्यस्तमोजसा राजन् क्रुद्धो रुद्रयवान्दकं ततः सुराणामसुरेणः परमदारुणः त्रेतामुखे नर्मदायां भगवत् प्रथमे युगे रुद्रैर्वसुभिरादित्ये तत्सुभ्यां पितृवान्वे मरुद्भिर्विवेशाद्धिर्विश्वे देवैर्मतुत्पतिं दृष्ट्वा वज्रधरं सक्रां शोचमानं स्वया श्रियः नामृष्ट्यन्नसुराराजन् मृधेवत्रपुरःसरा नमुचे संवरो नर्वादिमूर्धार्षवोमरः हयग्रीव शङ्कशरा विप्रचत्तिरयो मुखः पुलोमावृषपर्वाच प्रेतिर्हेतिरुत्कलः दैत्ययादानवायक्षा रक्षांसि च सहस्रश समाले माले प्रमुखा कार्तस्वरपरिच्छदाः प्रतिशुद्धेन्द्रनेशाग्रं मृत्योरपि दुरासदम् अभ्यर्दयन् सम्भ्रान्ता सिंहनादेन धर्मदाः गदाभिः परिघैर्वाणे प्रासमद्गरतो मरे शूले परस्वै खड्गैः शताग्नेभिर्वशुण्डिभिः सर्वतो वाक्यंशस्त्रे अस्त्रैश्च बहुदर्शभान् न ते दृश्यन्त सञ्चन्वा सरजाले समन्तवः पुङ्खानपङ्कपतिर्ज्योतयीन् शिवनवो नदे न ते शास्त्रास्त्रवर्षोगा याशे दोसरसैनिकाञ्चन्ना सद्यपदे देवैर्लघुहस्ते सहस्रदा अथ क्षीणास्त्रशस्त्रोगा शरीरेङ्गिरिशृङ्गतमोपलै अभ्यवर्षन् सुरबलं चिच्छेदस्तांश पूर्वतानक्षतान् स्वस्तिमतो निशाम्य सहस्रास्त्रपूगे रथपित्तनाथ द्रुमेदृशद्भिर्विविधादृशङ्गै रवेक्षतांस्तास्तसुरेन्द्रसैनिकान् सर्वे प्रयासा अहवन् विमोघा कृता देवगणेषु दैत्यै कृष्णानुकूलेषु यथामस्व क्षुद्रे प्रयुक्ता ऋषिरुक्षवाच ते स्वप्रयासं वितथं निरीक्ष्य हरावक्ता हतयुद्धदर्पाः पलायतायाजमुखेन सृज्यपतिं मनस्ते दधुरात्तसाराः भृत्योऽसुरास्ताननुगान् महेश्वी प्रधावध प्रेक्ष प्रभासे तत्पलायतां प्रेक्ष बलं च भग्नं भयेन तीव्रेण भयश्वीरः कालोपपन्नां रुचिरां मनस्विना ववाच वाचं पुरुषप्रवीरः हे विप्रचित्ते नमुचोपलोमन्मायानवर्यन् मयानरवत्संवरं मे शृणुध्वं जातस्य मृत्युर्ध्वै सर्वतः प्रतिक्रियायश्च न चेह क्लुप्ता लोको यशश्चात ततो यदेहमं को नाम मृत्युं न वृणीतयुक्तं दोषम्मताम्य मृत्युतुराप यद्ब्रह्मसन्धारणया जतासु कलेवरं योगरतो वजयुहाद् यद्ग्रणीर्वीरशेतेन वृत्तः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे इन्द्रवृत्तासुरयुद्धवर्णनं नाम दशमोऽध्यायः। श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। यदक्षर अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। अथ एकादशोऽध्यायः। श्रीशुकवाच त एवं संसदो धर्मं वच पत्युरचितः नैवागृह्णन् वयत्रस्ता पलायनपरानृपविशीर्यमाणं प्रीतानाम आसुरीममशुर्षभ कालानुकुले स्त्रितशे काल्यमानामनाथवा दृष्टवातपितः संक्रुद्ध इन्द्रशत्रुमर्षतः तान्यवायुर्यसा राजन्निवृत्त्येदमुवाचः किं न उच्चरतेर्मातुर्धावद्विपृष्टदुहते न हि भीतवदश्लाघ्यो न श्लग् सूर्यमानिनां यदि प्रधने श्रद्धा सारं वाक्शल्यकारधि अग्रे तिष्ठतमात्रं मे न चेद्राम्य सुखे स्पृहा एवं सृगणान् क्रुद्धो भीषयन् वपसारवन्वेदनात् सुमहान् प्राणो येन लोकापचेतसा तेन देवगणाः सर्वे वृत्रविस्फोटनेन वै
निपेतुर्मूर्छिता भूमौ यथेवाशनशामं ममार्धपद्भ्यां सुर सैन्यमात्रं निमीलताक्षं रणतुङ्गधर्मदगां कम्पयन्युद्यतशूलो सदां नारम्बनं यूथपतिर्यथोन्मद विलोक्यतं वज्रधरोत्यमर्षद स्वशत्रवेभिद्रवते महागदां जिक्षेपतामपतितिं सदृशा जग्राह वामेन कर्णलीलया सैन्द्रशत्रुगुपितो वृषं तया महेन्द्रवाहं गदयोग्रविक्रमः जघानकुम्भस्थलोन्नतद्मे तत्कर्म सर्वे सम्पूजयन् नृप एरावतो वृत्तगदाभिमृष्टो विघुर्णतोद्रः कुलेशाहतोर्दहं यथा अपासराद्भिन्नमुख सेन्द्र मंचन्न सप्तधनुर्वशार्धः न सन्नवायाय विषण्णचेतसे प्रायङ्क्त भूय सगदा महात्मा इन्द्रो मृतस्यान्तिकराभिमर्श भीतव्यधक्षत् बाहोवतस्ते सतं नृपेन्द्रावकाम्यारिपुं वज्रायुधं भातृडं विलोक्य स्मरश्च तत्करं नृशंसमह्यं शोकेन मोहेन यसञ्जगाद श्रीपितृवाच दृष्ट्या भवान् मे संवस्थितोरिपो यो ब्रह्मा गुरुः भ्रातृः च दृष्ट्या नणाद्याः मसत्तमत्र मत्शूलनिर्भिन्नदृशधृताचरा यो नोऽग्रजस्यात्मविदोद्विजास्ते गुरोरुपापश्च दीक्षितश्च विश्रम्य खड्गेन शरश्यां शेराश्च पृच्छत पशोरिवा करुणः स्वर्गकामः यदि श्रीदयाकीर्तिविरज्यतं गात्वां स्वकर्मणा पुरुषादैश्यगर्ह्यं कृच्छ्रेण मत्शूलविभिन्नदेहमस्पृष्टवह्निं समदन्ति गृद्धः अन्येनो ये द्वेह नृशंसमज्ञा ये द्युत्तरात्मा प्रदन्ति मह्यं तेर्भूतनाथान् सगणान् निषाद त्रिशूलनिर्भिन्नगलैरिजामि अथो हरे मे कुलशेन वीर यर्ता प्रमथ्येव शिरो यदीह तन्नानभूतबलिं विधाय मनश्वनां पादर्ज प्रवत्से सुरेशकस्मान्नोषवज्रं पुरस्तदेवैरणिमय्यमोघं मासंसयेष्ठानगतेद वज्रं शान्यस्फलं कृपणार्थे वैयाञ्च नन्वेषवज्रस्तवशक्रतेज हरेदधीचैस्तपसा च ते तदेनैव शत्रुं जैवष्णियन्त्रतो यतो हरिर्विजयः श्रीगुणास्तदा अहं समाधाय मनो यथाः सङ्कर्षणस्तच्चरणारविन्दे तद्वज्ररङ्हो ललितग्राम्यपाशो गतिं मनैर्याम्य भविद्लोकः पुंसां किलैकान्तधियां सुखानां या सम्पदो देवि भूमौ रसायां नराति यद्वेषोद्वेगाधर्मदः संप्रयास ते वर्गिकाया सविघातमस्मत्पतिर्विधत्य पुरुषस्य चक्र ततो न मेयो भगवत्प्रसादो यो दुर्बलीय यो दुर्लभो किञ्चन गोचरोऽन्यै अहं हरे तव पादैकमूल दासानुदासो भवितास्मि भूय मनः स्मरेतात् सुपतिर्गुणास्ते गृणीद्वाक्कर्म करोतु कायः दनाकपृष्ठं न च पारमेष्टं न सार्वभौमं न साधिपत्यं न योगसिद्धिर्पुनर्भवं न समञ्जसत्त्वापरिह्यकाङ्क्षयातपक्ष यमातरकस्तन्यं यथावत्स्वतराक्षदार्था प्रियं प्रियेव विशदं वषण्ण मनोरविन्दाक्ष ददक्षते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भवतस्वकर्मभिः त्वन्माय आत्मात्मजदार्गेः स्वासक्तचित्तशतनाथ भूयात् जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे वृत्तश्रेन्द्रोपदेशो नाम एकादशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। द्वादशोऽध्यायः ऋषिरुवाच एवं जिहासृन्नपदेवाजो मृत्युं वरं विजयान् मन्यमानः शूलं प्रक्रियाव्यपतत्सुरेन्द्रं यथा महापुरुषं केटभवसु ततो योगान्ताग्निकठोरजिह्वम् आवद्य शूलं सरसा सुरेन्द्र क्षप्ता महेन्द्राय विनद्यवीरो हतोऽसि पापेतिरुषा जगात आवदत्तद् विचलद्विहोल्गद्विनीक्षदस्प्रेक्ष मजात विक्लव वज्रेण वज्री शतपर्वणाचन भुजं तदस्योरगराजभोगं छन्नीकबाहु परेघेण वृत्तः संरब्ध आसादिगृहीतवज्रं हनो तथाडेन्द्रमथातरेवं वज्रं च हस्तान्यपतन्मघोनः वृत्यस्य कर्मातिमहद्भुतं दशुरासुराश्चारणसिद्धसङ्ग अपूजयस्तत्पुरहूतसङ्कटं निरीक्ष हाहेत विचकृशो ब्रह्म इन्द्रो न वज्रं जगृहे विलज्जतश्चतं सहस्तादरसन्निधो पुनः तमहावृत्तो हरात वज्रो जहि स्वशत्रुं न विषादकालयोत्सतां गोत्र कुत्र चदाततायनां जयसदैकत्र न वैपयत्मनां विनेकमुत्पत्तिलयस्थितीश्वरं सर्वज्ञमाद्यं पुरुषं सनातनं लोकासबालयस्ये मे स्वसन्ति विवशावसो वशे द्विजा एव शुचाबद्ध सकाले कारणम् ओजसो बलं प्राणम् अमृतं मृत्युमेव च तमज्ञाय जनोहेतुम् आत्मानं मन्यते गुणं यथा दारुमयी नारी यथा यन्त्रमयो मृगः एवं भूतानि मघवन् ईशतन्त्राणि विद्युवो पुरुषप्रकृतिर्व्यक्तम् आत्मा भूतेन्द्रियाश्रयाः शक्नुवन्त्यत्र सर्गादौ न विदायतनुग्रहात् अविद्वानेवम् आत्मानं मन्यते नीशमीश्वरं भूतेश्रेति भूतानि ग्रसते तानि स्वयम् आयुश्रीकीर्तिरेश्वर्यम् आशुष पुरुषस्य भवन्त्यैव तत्काले यथा निच्छोर्विपर्ययः तस्मात् कीर्तिशोर्जयापजयोरपि समस्या सुखदुःखाभ्यां मृत्युजीवितयोस्तथा सत्त्वं रजस्तमेति प्रकृतिर्नात्मगुणः तत्र साक्षिणमात्मानं यो वेदि न सद्यते पश्यमां निर्जितं शक्रं मृक्नायुधभुजं युधे कटमानं यथाशक्ति तव प्राणजिहीर्षया प्राणग्लयोऽयं समर ईश्वक्ष वाहनासन अत्र न ज्ञायते मस्य जयो मस्य पराजय श्रीशुकवाचेन्द्रो वित्रवच श्रुत्वा पूजया गृहीतवज्र प्रशंस्तमाः विस्मय इंद्रवाच अहो दानव सद्दोषि यशते मतिरिदृशी भक्त सर्वात्मनात्मानं श्रेदं जगदीश्वरं भवानतार्षन् मायां मे वैष्णवीं जनमोहिनीं यद्विहाय सुरं भावं महापुरुषतां गतः
खलविदं महदाश्चर्यं यदा रजः प्रकृतिस्तव वासुदेव भगवती सत्त्वात्मनिद्रामतिः यस्य भक्तिर्भगवती ययो निःश्रेयसे करे विक्रीडितो मृताम्भोद किं क्षुद्रेक्षादकोदकै श्रीशुकवाच इति प्रवाणामन्योन्यं धर्मयज्ञस्यान्नपयुधाति महावीर्यावेन्द्रवृत्तो यहाम्बुधै आवेद्यं परिगम्भृत्य काष्णाय समरन्दम इन्द्राय प्रहिणोद्घोरं वामहस्तेन मारुष स तु पितृश्च परिघं करं च करभोपमं चच्छेदयुगपद्देवो वज्रेण शतपर्वणा दुर्भ्योमत्कुलमौलाभ्यां बभू रक्तस्रवसुरै छन्नपक्ष यथा गोत्र खाद्पृष्ठो वज्रणाहतः कृत्वाधरां हरां भूमौ दैत्यो दिव्यात्रां नभो गम्भीरभक्तेन लेलिहोल्वणजिह्वा दृष्टा विकालकल्पाभिर्घसन्निव जगत्त्रयम् अतिमात्रमहाकाय आक्षेपस्त्रसाग्रेन् गिरिराट्पादचारीव पद्भ्यां निर्जयन् हरिं जग्रास समासाद्य वज्रणं सवाहनं महाप्राणमहावीर्यो महासर्प इव द्विपं वृत्तगस्तं तमालक्ष्य सप्रजापतिसुरा हा कष्टमिति निर्वण्य चक्रसु समहर्षय निर्गण्योपसुरेन्द्रेण न ममारोदरं गतः महापुरुषसन्नद्धि योगमायाबलेन च वित्वा वज्रेण तच्चुच्चं तत्कक्षं निष्क्रम्य बलविद्भुवो उच्चकर्तशरःसत्रोर्गिरिशृङ्गमवोजसा वज्रस्व तत्कन्धन्धरः समाशुवेगक्रन्तन् समन्तात् परिवर्तमानः न्यपातयेत्तावदहर्गणेन यज्ज्योतिषामयनये वार्त्यपत्ये तदा चखेदन्दुभयो विनोदुर्गन्धर्वसद्या समर्षङ्गा वार्तङ्गलिङ्गैस्तमविष्टवानां मन्त्रेण मुदा कुशभैरव्यवर्षन् वृत्यस्य देहान् निष्क्रान्तम् आत्मज्योतिर्दण्डवा पश्यतां सर्वलोकानामलोकं समपद्यत जयश्रीमद्भागवते महापुराणे पारमीसां संहितायां षष्ठस्कन्धवत्तवधो नाम द्वादशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरसङ्कल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ त्रयोदशोऽध्याय श्रीशुकवाच भृत्रिहते त्रयोते लोका विनाशक्रेण भूरिदा सबालायवन् सद्य विज्जुरा निवृतेन्द्रियः देवर्षिपितृभूतानि दैत्या देवानुगा स्वयं प्रतिजग्म स्वदर्शनानि ब्रह्माशेन्द्रदेस्तदा राजोवाच इन्द्रस्याति न विर्वेत्तं श्रोतुमिच्छामि वै पुनः येनाशंस गणोदेव हरिर्दुःखं कुतो भवेत्। श्रीशुकवाच वृत्रविक्रमसंविघ्ना सर्वे देवासर्षिवे तद्वधायार्थयन्निद्रं यच्छन् भीतो बृहद्वदाद् वाच स्त्रीं भूजलदुर्मयेणोने विश्वरूपवधोद्भवं विभक्तमनो गृह्णद्भिर्वृत्य हत्यां च मार्जनं। श्रीशुकवाच ऋषयस्तदुपाकर्ण्य महेन्द्रमिदमब्रुवन् भद्रं ते हयमेदिनमास्मभे हयमेदिनपुरुषं परमात्मानमीश्वरं दृष्ट्वा नारायणं देवं मोक्षसेवयद्भयात् ब्रह्मा पितृयागोग्नो मातृहाचार्यः भगवान् स्वादः पुलकशभोभापि श्रद्धिरन्यस्य कीर्तनात् तमश्वमेधेन महामखेन श्रद्धानुतस्माभिरनुष्ठतेन हत्वापि सब्रह्मचराचरं त्वं न लिप्स्यते किं खलनिग्रहेण। श्रीशुकवाच एवं तदभिप्रेमरत्वानः मरत्वानहनद्रिपं ब्रह्महत्याते तस्मिन्नाससादवृषाकविं तयेन्द्रश्वासहतापं निवृत्तेनाममाविशद हिमन्तं व्याचतां प्राप्तं सुखयन्ति विनो गुणाः तां ददर्शानुधावन्तीं चाण्डालीमिवरूपिणीं जरयावेपि मानाङ्गी यक्ष्माग्रस्तां रसक्पटां विकीर्यावालितान् केशांस्तिष्ठस्तिष्ठेतु वाष्णीं मीनगन्ध्यसुगन्धेन कुर्वते मार्गदूषणं नभोगतो दशसर्वां सहस्राक्षोपशाम्पते प्रागुदीचं दशं तूर्णं प्रविष्टो निपसामानसं स आवसत्पुष्करनालतन्तुं न लब्धभोगो यदिहाग्निदूतः वर्षाणि सहस्रमलक्षतं तत्सचिन्तयन् ब्रह्मपदाद्विमोक्षं तावत्र नाकं नहुषसास विद्यातपो योगबलानुभावः स सम्पदेश्वर्यपदान्नबुद्धिनीतास्त्रनिश्च गतिमन्द्रपत्न्या ततो गतो ब्रह्मगिरोपगूत हृतं वराध्याननिवारिताधः पापस्य दिग्वेदयातो जास्तं नाप्यभूत वितं विष्णुपत्न्या तं चं ब्रह्मर्षयोभ्येत्य हयमेधेन भारत यथावद्येक्षयाञ्चक्रो पुरुषाराधनेनः अथिज्यमाने पुरुषे सर्वदेवमयात्मनि अश्वमेधे महेन्द्रेण विदते ब्रह्मवादिवे सवेद्वाष्टपदो भूयानपि पापच नृप नीतस्थेन शून्याय निहारव भानुना सवाजमेधिन यतोदितेन विताय मानेन मरीचिमिश्रेष्ठादिज्ञं पुरुषं पुराणम् इन्द्रो महानासवधूतपापः इदं महाख्यानमशेषवात्मनां प्रक्षालनं तीर्थपदानुकीर्तनं भक्त्यो श्रियं भक्तजान्वर्णं महेन्द्रमोक्षं विजयं मरुत्वता पठेयुराख्यानविदं यथा यधु शृण्वन्त्यतो पर्वणिन्द्रियं धन्यं यशस्वं निखिलागमोचनं निपुञ्जयं स्वस्तिनं तथायुषं यजश्रीमद्भागवते महापुराणे पारमीसां संहितायां षष्ठस्कन्धेन्द्रवजो नाम त्रयोदशोऽध्याय श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरसङ्कल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। चतुर्दशोऽध्याय परीक्षितुवाच सरजस्तमस्वावस्य ब्रह्मन्मृत्यशपात्मना नारायणे भगवती कथमासीत् रामधिः देवानां शुद्धसत्त्वानां ऋषीणां चामलात्मनां भक्तिर्मुकुन्दचरणे न प्रायेणोपजायते रजोभिसमसङ्ख्याता पार्थिवैर्यजन्तव तेषां एके चैनेहन्ते श्रेयो वैमनुजादयः प्रायो मुमुक्षवस्तेषां केचनैव विलोद्विजोत्तमं मोक्षणां सहस्रेषु कश्चन मच्चेत सद्यति मुक्तानामपि सद्धानां नारायणपरायण सदुर्लभ
प्रशान्तात्मा कोटिष्वपि महामुने वृत्तस्तुत कथं पाप सर्वलोकोपतापनः यत्तं दृढमति कृष्ण आसी संग्राम उल्बणे अत्र न संशयो भूया श्रोतुं कौतूहलं विना यः पौरुषेण समरे सहस्राक्षमतोषयत् सूतवाच पारेक्षतोऽथ सम्प्रश्नं भगवान् बादरायणेन शम्य श्रुतधानस्य प्रतिनन्द्य वचो ब्रवीत् शिक्षुकवाच शृणुस्वा विदौराजन् इतिहासममं यथा श्रुतं द्वैपायनमुखान् नारदात् देवलादपि आसीत् राजा सार्वभौम सूरसेनेष्वे नृपाचत्रिकेतुर्दिख्यातो यस्यासीत् कामदं महि तस्य भार्य सहस्राणां सहस्राणि दशा भवन् शान्तानिकश्चापनृभो नलेभिर्दाशुदन्ततिं रूपोदारे वयोजन्म विद्येश्वर्यस्यादिभिः सम्पन्नस्य गुणे सर्वेश्चन्ता वन्ध्यापतिर्भोद्नतस्य सम्पदः सर्वा महिष्योभामलोचनाः सार्वभौमस्य भूश्चेयमभवन् प्रीतिहेतवः तस्यैकदा तु भवनम् अङ्ग्रा भगवान् ऋषिः लोकाननुचरेन्नेतानपात अपागच्छद्रदक्षया तं पूजयेत विधिवत् प्रत्युत्थानरणादिभिः कृतादित्यमुपासेत् स सखासीनं समाहितः महर्षिस्तत्त्वमुपासीनं प्रश्रयाव्रतं च प्रतिपूज्य महाराज समाभाष्येतमब्रवीत् अङ्ग्रा उवाच अभितेना वयं सुस्ते प्रकृतीनां तदात्मना यथा प्रकृतिभिर्गुप्तः पुमान् राजापि सप्तभिः आत्मानं प्रकृतिष्वद्या निधाय श्री आत्मयान राज्ञा तथा प्रकृतयो नरदेवाहिताधिया अविदारा प्रजामात्या भूत्या भृत्या श्रेण्योतमन्त्रणा पौराजान पदा भूव आत्मजा वशवर्तिनः यस्यात्मान वशस्तेषा चेत्या सर्वे तद्वशगा इमे लोकासबाला यच्छन्ति सर्वे बलिवतन्द्रताः आत्मनः प्रियतेनात्मा परतस्वतैव वा लक्ष्ये शब्दकामं त्वं चिन्तया सबलं मुखम् एवं विकल्पतो राजन् विदुषामनापि स प्रश्रयावनतोऽप्यः प्रजाकामस्ततो मुनिं श्रीचत्रिकेतुर्वाच भगवन् किं न विदितं तव ज्ञानसमाधिभिः योगिनां दुस्तपापानां बहिरन्तःशरीरिषु तथापि पृच्छय भूयां ब्रह्मन्नात्मनि चिन्तितं भवतो विदुषश्चापि चेदेस्तदनुज्ञा लोकपालिरभिप्रार्थ्य साम्राज्यैश्वर्यसम्पदा न नन्दयन्त्य प्रजं मां क्षत्रुट्कामामिवापरे ततः पाहि महाभागा पूर्वैश्वगतं यमः तथा तरेमदस्तारं प्रजा तद्वदेहिना श्रीशुकवाच इत्यर्थः स भगवान् कृपालुर्मणः सदा चरं त्वाष्टं तुष्टारमय जयद्विभो द्वेष्टा श्रेष्ठा चयाराज्ञो महिषीणां च भारत नाम्ना कृतद्यतस्तस्य यज्ञोच्चिष्टमदाद्विजः अथा नृपतिं राजन् भवितैकस्तवात्मजा हर्षशोकप्रदस्तभ्यम् इति ब्रह्मसतो ययो सापि तत्प्राशनादेव चत्रकेतुर्धारयत् गर्भं कृतद्युतिदेवीं कृत्तिकाग्नेर आत्मजं ततस्य अनुदिनं गर्भ शुक्लपक्षयोडभा बभृते शूरसेनेशस्तेजशासनके नृप अथ कालपावृत्य कुमारः समजायत जनयन् श्रुसेनानां शृण्वतां परमामदं दृष्टो राजा कुमारस्य स्नातः सुचिरलङ्कृतं वाजयित्वा शशोर्विप्रे कारयामास जातभागं तेभ्यो हिरण्यं रजतं भाषांस्याभरणानि च रामान् हयान् गजान्वादात् धेनुर्नामदान् षड्वर्षकामन्येषां पर्जन्यवदेहिनां धन्यं यशस्यमायुष्यं कुमारस्य महामनाः कृच्छलब्धेत राजर्षिस्तनेन दिनं विधो यथा निःश्वस्य कृच्छाप्ते धने स्नेहोन्वर्धित मातस्त्वतितराम्बत्रा स्नेहो मोहसमुद्भव कृतद्युते सपत्नीनां प्रजा कामज्रो भव चत्रकेतुरतिप्रीतिर्यथा दारे प्रजापतिन तथा निषञ्जज्ञ बालं लालयतोन्वहं तापर्यतप्यन्नात्मानं गरयन्त्यभ्यसूयया आनपत्येन दुःखेन राज्ञो नादरणेन च दिक्प्रजां श्रियं पापं पत्न्यश्चागृहसम्पदां सुप्रजापि सपत्नीभिर्दासीमिव तिरस्कृतां दासीनां गुणसन्ताप स्वामिनां परिचर्यया अभीक्ष्णं लब्धमानानां दास्या दासीवदुर्वा एवं सन्दुह्यमानानां सपत्न्या पत्रसम्पदा राज्ञो सम्मतवृत्तीनां विद्वेषो बलवानभूत् विद्वेषनष्टमतः स्त्रियो दारुणचेतसः करं ददु समाराय धर्मशानपतिं प्रद कृतद्युतेरजानन्ति सपत्नीनामगम्भः सप्त एवेति सञ्चिन्त्य निरीक्ष्य वज्रद्गिहे श्यानं स्वचिरं बालम् अवधार्य मनुष्विणे पत्रमार्यमे भद्र इति धात्रीमचोदयात् सासयान ब्रज्य दृष्ट्वा चौत्तारचोलोचनं घ्राणेन्द्रियात्मविश्यत्य यतास्मेत्यपतद्भुवि तस्या सदा कर्णे वशातुरां स्वयं ग्रन्थ्याकराभ्यामकच्चकैरपि प्रविश्यराज्ञे त्वरयात्मजान्तिकं ददर्शबालं सहसामृतं सुतं पपात भूमौ परिवृद्ध्या सुजा मुमोह विभ्रष्टशिरोरोहाम्बरा ततो नपान्तः प्रवर्तनो जना नराश्च नार्यश्च न संविरोधनम् आगत्य तुल्यवसनाः सदुःखिता ताश्च व्यलीकं रोधो कृतागस श्रुत्वामृतं पुत्रमलक्षतान्तकं वनिश्च दृष्टि प्रपतन् स्खलन्पथि स्नेहानुबन्धे यतया सुचावृशं विमूर्छतो न प्रकृतिं तुजे प्रति पपादबालश्वसवादमूले प्रतश्च विस्त्रस्य सरोरुहाम्र दीर्घं श्वसन्बाष्पकलो प्रोदितो निरुद्धकण्ठो न शाकभाषदं पतिं निरीक्ष्य ऋषचार्पितां तदा मृतं च बालं शतमेकसन्ततिं जनस्य रागी प्रकृतिश्च दुर्जा सती तधाना बिल्लाभचतुर्धा स्तनद्वयं गङ्गा मकन्दकण्डतं निषेञ्च देशान् जनबाष्पबिन्दुभिः विकीर्यकेशान् विग्रस्त्रज सदा सुशोच चित्रं कुररीव श्वश्वरम् अहो विधातस्त्वमतीबालशोह्यास्त्वात्मसश्च प्रतिरूपमीयसे परो न जीवत्य परश्रयामृति विपर्ययश्चेत्त्वमसि ध्रुवपरायणहि क्रमश्चेद्व्यमत्यजन्मनो शरीरनामस्तु तदात्मकर्मभिः यस्नेहपाशो नजसर्गवृद्धे स्वयं कृतस्ते तैमं प्रविश्यसि त्वं तातनारसि च मां कृपणामनाथं त्यक्तविचक्षुपतरं तव शोकदप्तम् अञ्जस्त्वरीमभता प्रजतस्तरं यद्ध्वान्तं
यायुः करुणेन यमेन दूरम् उत्तिष्ठता ततमे श्रुवो वैश्या स्वामाभयन्द्रवन्दनसंहृतं सप्तशिरं निशनयान भवान् प्रीतो वंशस्तनम् अपि वशचो हरणस्वकानाम् नाहं तनुज तदृशे हतमङ्गलाते मुग्धस्मितमोहितभीक्षणमानाब्जं किं वा गतोऽस्य पुनरन्वयमन्यलोकं नीनोघ्नेन शृणोमि किलाग्रस्ते शिशुकुवाच बिलवन्त्या व्रतं पुत्रमिति यत्र विलापने चत्रकेतुर्वशं दत्तमुक्तकण्ठरुरोधः तयोर्बलवतः सर्वे दम्पत्योस्तवनुपृता रुदुस्मनरानार्यः सर्वमासीदमे चेतनम् एवं कस्मरनापन्यं नष्टसंयमनायकं ज्ञात्वाङ्गरा नाम मुनिराजगामसनारद जयश्रीमद्भागवतमहापुराणे पारमसंहितायां षष्ठस्कन्धे चत्रकेतुलापो नाम चतुर्दशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। पञ्चदशोऽध्यायः। श्रीशुकवाच ऊचो त्वन्मृतगोपान्ते पततं प्रतगोपमं शोकाभिभूतं राजानं बोधयन्तो सदुक्तिभिः कोऽयं स्यात् राजेन्द्र भवान् यमनशोचिति त्वं चाशकतमः सृष्टो पुरदानिमतः ब्रह्म यथा प्रयान्ति संयान्ति स्रोतो वेगेन बालुकाः संयुज्यन्ते वियुज्यन्ते तथा कालेन देहिनः यथा धानास वेधाना भवन्ति न भवन्ति च एवं भूतेषु भूतानि चतुर्तानि समाया वयं च त्वं च ये मे तुल्यकालाशराचरा जन्ममृत्युर्यथा पश्चात् प्राङ्नैव मदनापि भो भूतिर्भूतानि भूतेषु सृजत्यवतिहन्ति च आत्मसृष्टे स्वतन्त्रैरन् अनपेक्षोऽपि बालवत् देहेन देहिनो राजन् देहदेहो विजाते विजादेव तथा बीजं द्वैहर्तवशाश्वत देहदेहि विभागोऽयमवक्य अविवेककृतपरा जातिव्यक्तिविभागोऽयं यथा वस्तूनि कल्पतः। श्रीशुकवाच एमाश्वासतो राजा चत्रकेतुर्युक्तिभिः प्रमृज्यपाणिनावक्त्रम् आधिम्लानमवासत। राजोवाच कोऽयवां ज्ञानसम्पन्नो महिष्ठो च महीयसा अवधूतेन वेषेण गुणाभिः समागतो चरन्ति यावनो कामं ब्राह्मणा भगवत्प्रिया मादृशां ग्राम्यबुद्धीनां बोधाय उन्मत्तलिङ्गिनः कुमारो नारदवरवोरङ्गिरादेवलो सदा अपान्तरतोऽभ्यासो मार्कण्डेयोत गौतमः वसिष्ठो भगवान् रामः कपिलो बादरायणी दुर्वासा याज्ञवल्क्यश्च जातु कर्णस्तधारुणी उरोमश्यश्च वनो दत्त आसुरी स पतञ्जलि ऋषिर्वेदशराबोध्य मुनिः पञ्चसरा सदा हिरण्यनाभ कौशल्य रस्वतदेव स्वतध्वज एते परे च सद्देशश्चरन्ति ज्ञानहेतवः तस्मादिवां ग्राम्यपशोर्मम मूढधियः प्रभो अन्धे तमसि भग्नस्य ज्ञानदीप उदीर्यताम्। अङ्ग्रा उवाच अहं ते पुत्रकामस्य पुत्रदोषङ्ग्रानपा एष ब्रह्म सदा साक्षात् नारदो भगवान् ऋषि इत्थं त्वां पुत्रशोकेन भग्नं तमसितस्तरे आतदर्हमनुस्मृत्य महापुरुषगोचरम् अनुग्रहाय भवता प्राप्ता भावाम्यः प्रभो ब्रह्मण्य भगवद्भक्तो नापि सेतुमर्हति तदेव ते परं ज्ञानं ददामि गृहमागतः ज्ञात्वान्याविनिवेशयं पुत्रमेव ददावहम् अधुना पुत्रनातापो भवतैवानुभूयते एवं दारगृहारायो विविधेश्वर्य सम्पदः शब्दादेश विषयाचला राज्याभिभूतया महिराज्यमलं कोशभूत्या मात्याजना सर्वेऽपि सुरसेनेम शोकमोहभयार्तदा गन्धर्वनगरप्रख्याः स्वप्नमाया मनोरथा दृश्यमानविनार्थेन न दृश्यन्ते मनोभवा कर्मविद्या रतो नाना कर्माणि मनसो भवन् अयं हि देहिनो देहो द्रव्यज्ञानक्रियात्मका देहिनो विविधक्लेशसन्तापकृतपावता तस्मात् स्वस्थेन मनसा विमृश्य गतिमात्मना द्वैते द्रवार्धविश्रम्भं तेजो भस्ममाविश नारदुवाच एतामन्त्रोपनिषदं प्रतीच्य प्रेतो ममायां धारयन् सप्तरात्रा दृष्ट्वा सङ्कर्षणं प्रभं यत्पादमूलमुपसृत्य नरेन्द्रपूर्वे सर्वादयो भ्रमं द्वितीयं विसृज्य सद्यस्तदीयमतुलानधिकं महित्वं प्रापुर्भवानपि परं न चरातुपैति। कृष्ण ओम् जय श्रीमद्भागवते महापुराणे पारमहंससंहितायां षष्ठस्कन्धे चत्रकेतुशान्तनं नाम पञ्चदशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। षोडशोऽध्यायः। श्रीशुकवाच अतदेव ऋषिराजन् सम्परितं मृदात्मजम् दर्शयत्वति होवाच ज्ञाति नामनुशोचतां नारदवाच जीवात्मनवश्य भद्रं ते मातरं पितरं च ते श्रेदो बान्धवास्तप्ता स्वचा त्वत्कृत्या वृषं तलेवनं समाविश्य शेषमायुषकृता वंशभोगान् पितरन्प्रातान् अधिष्ठानपासनां जीवाच कस्मिन् जन्मन्यमेव ह्यं विदरो मातरो भवन् कर्म विभ्राम्यमाणस्य देवधैर्यं न्यशुषु बन्धुज्ञातरिमध्यस्थ मित्रो दासीन विद्युषा सर्व एवै सर्वेषां भवन्ति क्रमशो मिथा यथा वस्तूनि वन्यानि हेमादीनि ततस्तथा पर्यटन्ति नरेश्वं जीव योनिषु कर्तुषु नित्यस्यार्थेषु सम्बन्धो नित्यो दृश्यते निषु यावाद्यश्ये सम्बन्ध्यो महत्त्वं तावदेवं योगनितो जीव सनित्यो निरहङ्कृता यावद्यत्रोपलभ्येत तावत् सत्त्वं तस्य तत् एष नित्यो व्यसोष्म एष सर्वाश्रयस्वधिक आत्मा माया गुणैर्विश्वम् आत्मानं श्रयते प्रभो निर्स्यात् प्रियकस्य न प्रियस्वपरोऽपि वा एका सर्वाद्यां दृष्टां कर्तनां गुणदोषयो अनादत्तात्माय गुणं न दोषं न क्रियाफलम् उदासीन परापरतृकीश्वर श्रीशुकवाच इत्युच्यते गतो जीव ज्ञात यस्तश्यते तदा विस्मृतामचोदशोकं छन्द्वात्मश्ने शृङ्खलां निरीत्य ज्ञाते
देहं गत्वचता क्रिया त्यत्यर्जुतस्त्यजं स्नेहं शोकमोहभयार्दितं बालग्नोवृत्तास्तत्र बालहत्यातप्रभा बालहत्या प्रथम चेर ब्राह्मणे यन्निरूपितं यमुनायां महाराज स्मरन्त्योतिभाषतं साहित्यं प्रतिबध्यात्मा चत्रकेतुज्योतिभिः गृहान्धकूपान् निष्क्रान्तः सरः पङ्कादिवप्रभकालिन्द्यां विधिवर्षणात्वा कृतपुण्यजलक्रियः मौनेन संयतप्राणो ब्रह्मपुत्रापवन्दत अथ तस्मै प्रपन्नाय भक्ताय प्रयतात्मने भगवन्नारद प्रीतो विद्यामेतामुवाच ॐ नमस्तभ्यं भगवते वासुदेवाय धीमहि प्रद्युन्मानिरुद्धाय नमः संकर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्ते आत्मारामाय शान्ताय निवृत्तद्वैततिष्ठे आत्मनन्दानुभूत्यैव न्यस्तशक्तिर्ममेन वा ऋषिकेशाय महते नमस्ते विश्वमूर्ते वजस्योपरिधे प्राप्य य एको मनसा सह अनामरूपस्यन्मात्र सौव्यन्नः सदसत्परः यस्मिन्निदं यदश्चेदं दृष्ट्यत्यप्येति जायते मृण्मयश्चैव मज्जातिस्तस्मै देवब्रह्मणे नमः यन्नस्पृशन्ति देवतरमनो बुद्धिन्द्रियासव अन्तर्बहिश्वविदतं व्योमावत्तन्नतोऽस्म्यहं देहेन्द्रियप्राणमनोधियोमि यदंश विद्या प्रचलन्ति कर्मसु नेवान्यदालोहमिवाप्रतप्तं स्थानेषु तद्द्रष्टुमुपदेशमेति ओं नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपते सकलसात्वतपरिव्रणनकरकर कमलकोटमलोपलालितचरणारविन्दयुगलपरमं परमेष्ठिं नमस्ते श्रीशुकवाच भक्ता एतां प्रपन्नाय विद्यामादिश्य नारद या वाङ्ग्रसासाकं धाम स्वयंभवं प्रभो चित्रकेतुस्तु विद्यां तां यथा नारदमाशदं धारयामास दत्ताहमभ्यच्च सुमायता ततश्च सप्तरात्रान्ते विद्याधार्यमाणया विद्याधराधिपत्यं स लेभे प्रत्यतं नृपः तदा कतिपयाहोभिर्विद्येध्यमनोगते जगामदेव देवस्य शेषस्य चरणान्तिकं मृणालगौरं श्रुतिवासदं स्फुरन् किरीटकेयोरकटित्रकङ्कणं प्रसन्नभक्तारुणलोचनं धृतं ददर्श सिद्धे स्वरमण्डले प्रभं तद्दर्शनद्वस्य समस्तकिलविषये स्वच्छावलन्ता करणोभ्ययान्मुनि प्रवृद्धिभक्त्या प्रणयाश्लोचने प्रयष्टरोमानमदादिपुरुषं स उत्तमश्लोकपदावजविश्रां प्रेमाश्रुलेशै रूपमे ह्यन्मुः प्रेमो परद्दाखिलवर्णवरगमो निराशकत्तं प्रशमीडितं जलं ततः समाधाय मनोमनिष्यामवाश एतत् प्रतिलब्ध्वागसो नियम्य सर्वेन्द्रियबाह्यवर्तनं जगद्गुरुं सात्वतथास्त्रविग्रहं चत्रकेतुर्वाच अजिताजितः सममतिभिः साधुभिर्भवान् जतात्मभिर्भवताभिजितास्तेऽपि च भवतामकामात्मनां य आत्मदोतिकरुणः तव विभः खलु भगवन् जगदुदयस्थितिलयादीनि विश्वसृजस्तेषां सत्रमशाः स्पर्धन्ते विधकमे मत्या परमाणु परं वहतोस्तमाद्यन्त्यान्तर्वर्त्यन्त्रेव दुरः आदावन्तेऽपि च सत्त्वानां यद्ध्रुवं तदेवान्तरालेऽपि क्षत्यादिविषये दिविरेश कलावृतः सप्तभिर्दश गुणोत्तरैराण्डकोशः यत्र पतत्यणुकल्पः सहाण्डकोटिकोटिभिस्तदन्तविषयत्रशो नरपशवो योपासते विभूतिर्न परं स्वाम तेषामाशस ईश तदनुपनिश्यन्ति यथा राजकुलं कामधियस्त्वैरचिता न परमयोहन्ति कथाकर्मबीजानि ज्ञानात्मन्यगुणमये गुणगतयोश्च द्वन्द्वजालानि चितमजि तदा भवता यदाह भागवतं धर्ममनवद्यं निष्किञ्चनाये मुनय आत्मा रामायमुपासते वर्गाय विषममतिर्यत्र नृणां त्वमहमिति मम तवेदे च यतन्यत्र विषमधिया रचितो यः स यविशुद्ध क्षयिष्णुरधर्मबहुल क्वक्षेमो निजपरयोः क्यानर्थः स्वपरद्रोहा धर्मेण स्वद्रोहात् तव कोपः परिसंपीडया च तथार्थमः न व्यभिचरते तवेक्षा ययायव्यतो भागवतो धर्मः स्थिरचर सत्त्वकदम्बेषु पृथग्धियो यमुपायते त्वार्या न हि भगवन् न घटितमिदं त्वद्दर्शनान्नृणामखिलपापक्षय यन्नाम सकृच्छवणात् पुल्कशगोपि विमुच्यते संसारात् अथ भगवन् वयमधुना त्वदवलोपपरिमृष्टाशयमलासुरर्षीणायुधं तावकेन कथमन्यथा भवति विदितमनन्तं समस्तं जगद तव जगदात्मनो जनैरिहाचरितं विज्ञाप्यं परमगुरोः केतव सवितुर्वकद्योते नमस्तुभ्यं भगवते सकलजगत्स्थितिलयोदयेशाय दुरवशतात्मकते यो यां विदा परमहंसाय यं वेश्वसन्तं न विश्वसित स्वयन्ति यं चेकितामनोचित्योच्चकन्ति भूपण्डलं सर्षपायति यस्य मूर्ध्नि तस्मै नमो भगवते स्तो सहस्रमूर्धे श्रीशुकवाच संस्तो भगवानेव अनन्तस्तमभाषत विद्याधर प्रीतिश्चत्रकेतुं कृद्वः श्रीभगवानुवाच यन्नारदाङ्गिरोभ्यां ते व्यातं मेनुशासनं संसिद्धोऽसि दयाराजन् विद्यादर्शनाच्च मे अहं वैसरभूतानि भूतात्मा भूतभावना शब्दब्रह्म परं ब्रह्म मम वैशाश्वतीतनो लोके विदतमात्मानं लोकं चात्मनि सन्ततम् उभयं च मया व्याप्तं वै चैवोभयं कृतं यथा सुप्तपुरुषो विश्वं पश्यत्यात्मनि आत्मानमेकदेशस्थं मन्यते स्वप्नोत्थित एवं जागरणादीनि जीवस्थानानि चात्मना मया मात्राणि विज्ञाय तद्दृष्ट्वारं परं स्मरेत् येन प्रसुप्तपुरुषः स्वापं वेदात्मनात्मना सुखं च निर्गुणं ब्रह्म तदात्मानमवेहिमा उभयं स्मृतल्पं स्वप्रस्वापप्रतिबोधयो अन्वेति वितरेच्छ्वेत तज्ज्ञानं ब्रह्म तत्परं यदेतत् विस्मृतं वंशमद्भावं भिन्नमात्मनः
तदा संसार एतस्य देहो मृतिर्मतिः लब्धुयमानशं योनिं ज्ञानविज्ञानसम्भवम् आत्मानं यो न बध्येत न गच्छेत् सममाप्नुयात् स्मृत्विहायां परिक्लेशं ततः फलविपर्ययम् अवयवचापनीहायां सङ्कल्पाद्भ्रमेत्तभि सुखाय दुःखमोक्षाय कुर्वादेदं प्रतिक्रिया ततो निवृत्तिर्प्राप्तिर्दुःखस्य च सुखस्य च एवं विपर्ययं बद्ध्वा नृणां विज्ञापमानाम् आत्मनश्च कथं सूक्ष्मां स्थानत्रयं लक्षणां दृष्टस्वताभिर्मात्राभिर्नमक्तस्वेन ते सा ज्ञानविज्ञानसन्तुष्टो मद्भक्तपुरुषो भवेत् एतावानेवमनजिर्योगनैपुणबुद्धिः स्वार्थ सर्वात्मना ज्ञेयो यत्परात्मैककनदर्शनं त्वमेतश्रद्धया राजन् न प्रमत्तवचो मम ज्ञानविज्ञानसम्पन्नो धारयन्यासोद्यसी श्रीशुकवाच आश्वास्य भगवानत्यं चन्द्रघेतं जगद्गुरुपश्य तस्य विश्वात्मा ततश्चान्तर्दधे हरि यजुश्रीमद्भागवते महापुराणे पारं सुसंहितायां षष्ठस्कन्धे चतुर्केतो परमात्मदर्शनं नाम षोडशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्याय श्रीशुकवाच इतश्चान्तरतोऽनन्त्यस्तस्य कृत्वा दिशे नमः पद्यादरचत्रिकेतुश्चारगगनेचर सलक्षं वर्षलक्षाणाम् अभ्यातबलेन्द्रिय स्तूयमानमहायोगी मुनिविशुद्धचारणे कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धसूरे मे विद्याधरस्त्रीभिर्गापयन् हरमीश्वरम् एकदास विमानेन विष्णुदत्तेन वा स्वतागृशं ददृशे गच्छन् परिहितं शुद्धचारणे आलिङ्ग्याङ्गीकृतां देवीं बाहुनां मुनिसंसदि अवाचतेभ्यः शृण्वत्या जहासोच्चिस्तदन्तिके चत्रिकेतुर्वाच एषु लोकुरु साक्षात् धर्मं भक्ताश्रयीणाम् आस्ते मुख्यसभायां मे मिथुनी भूमि भार्या जटादरस्थिव्रतवा ब्रह्मवादी सभापति अंगीकृत्यं श्रियं चास्ते गर्वी प्राकृतो यथा प्रायशः प्राकृतस्यापि स्त्रियं रसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदस्य स्त्रियं श्रीशुकवाच भगवानपि तच्छ्रुत्वा प्रश्यागादधि नृपतुष्णीं बहुव सदसि सौभ्यास्य तदनुव्रता इत्यतद्वीर्यविदुषी ब्रुवाणे वैयशोभनं नृषाः देवदष्टाय निर्जितात्माभिमानिने पर्वत्यवाच अयं किमधनालोके शास्त्रादन्नतरक्प्रभो अस्मद्बधानां दुष्टानां निर्लज्जानां च विप्रगेत् न वेदधर्मं कल्पद्मयो निन्न ब्रह्मपुत्रा भगुनारदाद्या न वै कुमारा कपिलो मनुष्य यो नो निषेधन्त्यनिवर्तने निवर्तनं हरिम् एषामनुद्धेयपदाब्जयोग्यं जगद्गुरुं मङ्गलमङ्गलं स्वयं यक्षत्रबन्धु परिभूय सूर्यन् प्रशास्ति दृष्ट्यस्तदयं हि दण्ड्या नायमरति वैकुण्ठम् आदमूलोपसर्वणं सम्भावितमतिस्तब्ध साधुभिः परिशासदम् अतः पापि असंयोनिम् आसुरं न हि दुर्मते यते भूय महतां न कर्ता पत्रकिल्वशं श्रीशुकवाच एवं सप्तश्चत्रकेतुर्विमानादपरिहस प्रसादयामास तिं बोधां नम्रेण भारतस्य त्रिगुतरुवाच प्रतिगृह्णामि देशापम् आत्मनोञ्जननामुखे देवे मर्ता यत्प्रोक्तं पूर्वदिष्टं हि तस्य संसारचक्रे एतस्मिन् जन्तुरज्ञानमोहितः ब्राह्मण सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मानपरश्चापि कर्ता स्यात् सुखदुःखयो कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् कशापकोन्ननुग्रहः क्व स्वर्गो नरकः को वा किं सुखं दुःखमेव एकस्य तु भूतानि भगवान् आत्ममाया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कला न यस्य कश्चिदेतः प्रदीपो न ज्ञाति बन्धं न परो न च समस्व सर्वत्र निरञ्जनस्य सुखेन रागः कुत एव रोषः तथापि तच्छक्ति विसर्गेषां सुखाय दुःखाय यतायताय बन्धाय मोक्षाय च मृत्युजन्मनो सही गणां संसृत एव कल्पते अथ प्रसादेन त्वं शापमोक्षाय वामिनि यन्मन्यस्य साधुक्तं मम तक्षम्यतां सति श्रीशुकवाच यदि प्रसादिकृसो चत्रकेतुर्नमः जगामस्वाभिमानेन पश्यतो स्मयतोस्तयो ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीद् देवर्षिदैत्यसद्यानां पार्षदानां च शृण्वतां श्रीरुद्रवाच दृष्टवत्य शस्त्रोणि हरिरद्भुतकर्मणः माहात्म्यमृत्यवत्यानां निःस्पृहाणां महात्मनां नारायणपरासर्वे न कुतश्चन व्यति स्वर्गापवर्गनरकेष्वभितल्यार्थदर्शनः देहिनां देहसंयोगात् द्वन्द्वानीश्वरलीलया सुखं दुःखं हृदयजन्म शापोनुग्रह एव च आविवेककृतभंसो यथवेनैवात्मवे गुणदोषविकल्पश्चात् विदेवस्त्रजवत्कृतः वासुदेवे भगवती भक्तिमद्वैतां नृणां ज्ञानवैराग्यवीर्याणां नेह कश्चिद्विपाश्रया नाहं विरिञ्चो न कुमारनारदो न ब्रह्मपुत्रा मुनयश्रेयसा विदामि यस्य हितमंसकांसका न तत्स्वरूपं प्रतिगीषमानिनः न यस्यास्ते प्रिय कश्चिन्नाप्रियस्वपरोऽपि वा आत्मवात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभागश्चत्रकेतुप्रियो नघः सर्वत्र समदृक्सान्तो ययं चैवाच्युतप्रियः तस्मान्न विस्मयकार्य पुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु स्मदर्शुषु श्रीशुकवाच इति श्रुत्वा भगवतः शिवस्योमाभिभाषतं बहुवशान्तधीराजन् देवी विगतविस्मयः इति भागवतो देव्या प्रतिशप्तोमलन्तभा मूर्ध्ना सञ्जगृहे शापमेव एतावत्साधुलक्षणं यज्ञे त्वष्टदक्षिणाग्नो दानवीं योनिमाश्रता वृत्त इत्यभिख्यातो ज्ञानविज्ञानसंयुत एतत्ते सर्वमाख्यातं यन्वान् त्वं प्रपृच्छसि प्रत्यस्यासुरजातेश्च कारणं भगवन्वते इतिहासमहं पुण्यं चतुर्केतुर्महात्मनः महात्म्यं विष्णुभक्तानां श्रुत्वा बन्ध्वात्ममुच्यते य एतत्प्रातरुत्थाय श्रद्धया वाक्यतः पठेत् इतिहासं पुरा हरिं स्मृत्वा स याति परमां गतिं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चतुर्केतुशापो नाम सप्तदशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरसङ्कल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ अष्टादशोऽध्यायः। श्रीशुकुवाच प्रश्नस्तु पत्नी सवितुः सावित्रीं यातिं त्रयीम् अग्निहोत्रं पशुं सोमं चातुर्मास्यं महामखान् शुद्धिगर्भस्थ सिद्धिर्भगश्च भार्याङ्ग महिमानं विभुं ब्रह्म आश्रुषं च प्रारोहं कन्यां प्रासूतसुप्रभृतां धातु कुहुस्नीवाली राकाचानुमतस्तथा सायं दर्शमतः प्रातः पूर्णमासमनुक्रमात् अग्नीन् पुरुष्यानादत्तक्रियायां समनन्तरः चर्षणी वरुणस्यासीत् यस्यां जातो भृगुपुनः वाल्मीकिश्च महायोगी वल्मीकादव भगवत्किल अगस्त्यस्य वसिष्ठस्य मित्रावरुणयोर्षि रेतः श्रीचतुर्कं उर्वश्यासन्निधौ कृतं रेवत्यां मित्र उत्सर्गमरिष्टं विपुलं दधात् पौलम्यामिन्द्र आदत्त त्रीन् पुत्राणि तेन श्रुतं जयन्तं ऋषभं तात तृतीयं मीढशं प्रभवरुक्रमश देवस्य मायावामनरूपिणः कीर्तौ पत्न्यां रश्लोकस्तस्यासनसौभगादयः तत्कर्मगुणवीर्याणि काश्यपस्य महात्मनः पश्चादवक्षामहेदत्यां यथा भावततारः अथ कश्यपदायादान् दैतयान् कीर्तयामिति यत्र भगवतः श्रीमान् प्रह्लादो बलिरेव च दितेर्द्वाविवेयादौ दैत्यदानववन्दितौ हिरण्यकशपुर्नाम हिरण्याक्षस्य कीर्तितो हिरण्यकशपुर्भार्या कया दुर्नामदानवी जम्बशतनया दत्ता शुभे चतुरापदान् सल्लादं रागुनल्लादं ह्लादं प्रह्लादमेव च तत्त्वसासङ्गका नाम राहं विप्रचतो गृहे शिरोराद्यस्य हरिश्चक्रेण प्रभुतो मृतं सल्लादस्य कृतर्भार्या सूतपञ्चजनं तथा यादस्य धमनिर्भाया सूतवातापिमल्वलं योगस्त्याय त्वतिथै पेचे वातापिमल्वल अनुल्यादस्य सूर्म्यायां बाष्कलो मेषस्तदा विरोचनस्तु प्राल्भादिर् देव्यास्तस्या भवद्बली बाणज्येष्ठं पुत्र शतमशानायां ततो भवतस्यानुभावस्य श्लोक्य पश्चादेवावदाश्यते बाण आराध्य कृशं लेभे तद्गुणमख्यतां यत्पार्श्वे भुवनास्ते याद्यपि परबालका मरुतश्च द्वितीय पुत्राश्चत्वारिंशन्वादका ता आसन्न प्रजा सर्वे नीता इन्द्रेण सात्मतां राजोवाच कथं तो आसुरं भावमुपह्योत्पत्तकं गुरु इन्द्रेण प्राप्ता सात्म्यं किन्तु स्वादं कृतो हिने यते एमे यद्यथे ब्रह्मन् ऋषयो हि मया सह परिज्ञानाय भगवस्तन्यो व्याख्यातुमर्हसि सुतवाच तद्विष्णुरातस्य स वादराणीर्वचो निशम्यादर्थमल्पर्थपा सभाजय सन्निवृतेन चेतसा जगाद सत्रायण सर्वदर्शन श्रीशुकुवाच यथपुत्रा द्विशक्रपाष्णिग्राहिण विष्णुनामन्याशोकदीप्तेन ज्वलन्ति परिचिन्तय कदा नो भ्राते हन्तारम् इन्द्रियारामबल्वणम् आक्लिन्नरतयं पापं घातयित्वा श्रेयसुखं कृमिबिड्भस्म संज्ञासेद् यस्य शापेतस्य च भूतदत्तत्कृते स्वार्थं किं वेदनरयोतः आशासानस्य तस्येदं ध्रुवमन्नर्द्वरचेतसा मदशोषकेन्द्रस्य भूयाद्येन सुतो हिमेति भावेन सा भर्तुराचारा सत्कर्तृयं शुश्रूषयानुरागेण प्रश्रयेण तमेन च भक्त्या परमयाराजन् मनोज्ञैर्बल्कुभाषति मनोजग्रा भावज्ञा सुस्मितापाङ्गवीक्षणे एवं श्रुता जडीभूतो विद्वानपि पदग्ध्या बाणमित्याविवशो न तच्छत्रं हि यशति विलोक्यैकान्तभूतानि भूतान्यादौ प्रजापति श्रियं चक्रेषु देहा यया पुंसामतिरथा एवं शुश्रूषदस्तात् भगवान् कश्यपस्त्रिया प्रयश्य परमप्रीतो दिति महाविवन्द्य च कश्यपवाच वरं वरे वामोरो प्रीतस्तेहमनन्दिते स्त्रिया भरतरि सप्रीते ककाम इह चागमः पतिरेव नारीणां देवतं परमं स्मृतं मानसहस्रभूतानां वासुदेवश्रियपति स एव देवता आलिङ्ग्य नामरूपविकल्पते यज्जते भगवान् पम्मे स्त्रीविश्वपतिरूपधरे तस्मात् पतिप्रधानार्य श्रेयस्कामासमध्यमे यन्तीनन्यभावेन पतिमात्मानमीश्वरं सोऽह्यं त्वयार्चितो भद्रे यदृग्भावेन वक्त्यता वदत्ते तं पादे काममस्त्रीणां सुदुर्लभतिरुवाच वदो यदि मे ब्रह्मन् पुत्रमिन्द्रणं रे अमृत्यमृतपुत्राहं येन मेघातिदोषतो निशम्य तद्वचो विमरावरितप्यत अहो अधर्मः स्वमहानद्य मे समुपस्थित अहो अधे अद्येन्द्रियारामो योषन्मय्येह माया गृहीतचेता कृपणः पतिष्ये नरके ध्रुवं कोऽतिक्रमो न वर्तन्त्या स्वभावमीयुषता जन्माङ्गतावधं स्वार्थे यदहं जितेन्द्रियः शरत्पद्मोत्सवं वक्त्रं वचःसहस्रवणामृतां हृदयं श्रद्धारावं श्रीणां गोवेदचेष्टतं न हि कश्चित् प्रियं श्रीणाम् अञ्जसा श्वाससात्मनां पतिं पुत्रं भ्रातरं वा घ्नन्त्यर्थैघ्नातयन्ति च स्वप्रतिश्रुतं ददामीति वचस्तन्नं मृषामरेद्बधं नारति चेन्द्रोऽपि तत्रेदमुपकल्पते इति सञ्चिन्त्य भगवान् मारीचः कुरुनन्दन उवाच किञ्चित् कपित आत्मानं च परिजनं श्रीकश्यपवाच पुत्रस्ते भवतावद्रेन्द्रहादेव बान्धवः संवत्सरं व्रतपदं यज्ञञ्चोधारयिष्यति दितुर्वाच धारयिष्ये व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि चेन् श्रद्धानि नव्नतं घ्नन्ति यानि तु कश्यपवाच न हिंस्याद्भूतजातानि न स्वपिन्नानृतं वदेत् नच्छन्द्यान्न करोमाणि न स्पृशेद्यतमङ्गलं नाप्सोष्यायान्न कप्येत न सभ्यासंभाषेतु दुर्जने न वसीतादौतवासश्रयं च विधृतां क्वचिन्नोच्चिष्टं चण्डकान्नं च शामशं रसलादं भञ्जीतोदक्यादृष्टं विवेदञ्जलनात्वपः नोच्चिष्टा स्पृष्टशैला सन्धाया मुक्तमूर्जा अनर्जता संयतवाङ्
नासं भीता बहिश्चरे नाधौतपादाप्रेता नार्दपान्नो दक्षरा सहित नापराङ्गान्यर्न नग्नान च सन्धिः द्योतवास चरण्यं सर्वमङ्गलसंगता पूजयेत् प्रातराशागात् प्राग्गोभिप्रांश्यामच्युतं स्त्रियो वीरवधेश्चार्चै स्रग्गन्धवलिमण्डनीपदं चार्च्य पदश्रेष्ठ ध्यायेत् कोष्ठगतं च तं संवत्सरं पुंसवनं व्रतमेतत् विप्लुतं धारयिष्यति चेतव्यं शक्रः भविता सदा बाणमित्यभिप्रेत्यात दितिराजन्महामना काश्यपं गर्भमादत्त व्रतं चाञ्चोदधारसा मातृश्वशुरभिप्रायमिन्द्र आज्ञामानव शुश्रूषणेनाश्रमस्थां दितिं पर्यचरत् कवे नित्यं वनास्वमनसा फलमूलसमित्कुशान् पुत्र पत्राङ्कुरमदोपश्व काले कालपाहरत एवं तस्य व्रतस्थाप्य व्रतच्छद्रं हरिण्यपाप्रेष्वपरि चरजुह्यो मृगा हैव मृगागति नाद्य गच्छत् व्रतच्छद्रं तत्परोतमहीपदे चन्तां तीव्रां गतशक्र केन वे शाचभक्त्यः एकदा सा तु सन्ध्यायामच्चिष्टाप्रतिकर्षता अस्पृष्ट्या वारिधोताङ्ग्री सस्वापविधमोहिता लब्ध्वा तदनन्तरं शक्रो निद्रापयति चेत् स दिते प्रविष्टमुदरं योगेश्वरयोगमाया चकृत सप्तधागर्भं भद्रेण कनकप्रभं रुदन्तं सप्तदैकैकं मारोदितान् प्रभा ते तमोच प्राट्यमाना सर्वे प्राञ्जलयो नृपातो जघांसि गर्मेन्द्र भ्रातरो मरुतस्तव मावेष्टभ्रातरो मह्यं यूयमित्याकोशिक अनन्यभावान् पार्षदानान् आत्मनोमृतां गणान् नवमारतिर्गर्भ श्रीनिवासानुकम्पया बहुधाकशलक्षण्य द्रुण्यश्रेण यथा भवान् सकृष्टादिपुरुषो पुरुषो याति संहितां संवत्सरं किञ्चिदूनं दत्या यद्विरचत सज्जरन्द्रेण पञ्चाशद्देवास्तेमरतो भवन् व्यपोह्यमातृदोषं ते हरिणासमुपाकृतादितिरुत्थाय दोषे कुमारानलप्रभान्द्रेण संगतां देवी पर्यदश्यतनिन्दता अथेन्द्रमाहताताहम् अदातिन्याम् आदित्यानां भयावहम् अपत्यमिच्छन्नचरं व्रतमेतत्सुस्करम् एकशङ्कल्पदापुत्र सप्त सप्ताभवन् कथामेदेवी तन्पुत्र सत्यं कथयमामृषा इन्द्रवाच अम्बदेहं व्यवसतम् उपधार्यागतोऽन्तिकं लब्धान्तरोच्छदं गर्भम् अर्थवृद्धिन्नधर्मेत् कुतो मे सप्तधा गर्भ आसन् सप्तकुमारका तेऽपि चैकैकशोभृक्ना सप्तधानाप्यमं रिरे ततस्तत्परमाश्चर्यं वीक्ष्याद्यवसतं मया महापुरुषपूजाया सद्धि काप्यनुषङ्गिणी आराधनं भगवती हिमाराशस येनो निच्छन्त भेपरं त्वे स्वार्थे कुशला स्मृता आराध्यात्मवृतं देवं स्वात्मानं जगदीश्वरं को वृणीति गुणस्पर्शं बुधस्यान्नरकेऽपि यदं मम दौर्जन्यं बालिशश्च महीयसि क्षन्तुर्मयसि मातस्त्वं दृष्ट्वा गर्भो मृतोत्थतः श्रीशुकुवाच इन्द्रस्तयाभ्यनुज्ञातः शुद्धभावेन तुष्ट्या मरद्भिसहितां नत्वा जगाम त्रिदिवं प्रभो एवं ते सर्वमाख्यातं यन्मां त्वां परिपृच्छसि मङ्गलं मृतां जन्म किं भूय कथवामते जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे मरुद उत्पत्तिकथनं नाम अष्टादशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। एकोनत्रिंशोऽध्यायः राजोवाच व्रतं पुंसवनं ब्रह्मन् भविता यदीरतं तस्य वेदमिच्छामि येन विष्णु प्रसीदति। श्रीशुकवाच शुक्ले मार्गशरे पक्षे योषिद्भर्तृनुज्ञा आरभेत व्रतं सर्वकामिकमादितः निशम्यमृतां जन्म ब्राह्मणानो मन्त्र च स्नात्वा शुक्लदते शुक्ले वशितालङ्कृताम्बरे पूजयेत् प्रातराशात् प्रात् भगवन्तं श्रिया सह अलं ते निर्वेक्ष्याय पूर्णकामो नमस्तुते। महाविभूतिपते नमः सकलसिद्धये यथा त्वं कृपया भूत्या तेषामीनो सा जुष्ट ईशगुणे सर्वेस्ततो श्री भगवान् प्रभु विष्णुपत्नीं महामाहे महापुरुषलक्षणे प्रिये था मे महाभागे लोकमातर्नमस्तुते। ओं नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपते सह महाविभूतिभिर्बलिवेमपहराणीति अनेना हर मन्त्रेण विष्णुरावाहनार्घ्य पाद्योपस्पर्शनस्नानवास उपवीद विभूषण गंधपुष्पदीपो धूपदीपोपहारादिपचाराश्च समाहितोपाहरेत् हविशेषं तु जुह्यादनले द्वादशाहुतिः। ओं नमो भगवते महापुरुषाय महाविभूतिपते स्वाहेति श्रियं विष्णुं च प्रदावाशं प्रभवाभो भक्त्या सम्पूज्ये नित्यं यदि चेत् सर्वसम्पदा प्रणमेद्दण्डवद्भूमौ प्रत्ये प्रणमेन चेतसा दशवारं जपेन्मन्त्रं ततः श्रोत्रमुदीरयेत्। जवां तु विश्वस्य विभो जगतकारणं परम् इयं हि प्रकृतिः सूक्ष्मा माया शक्तिर्वृत्त्या तस्य ईश्वरः साक्षात् त्वमेव पुरुषः परः त्वं सर्वज्ञ यज्ञेयं क्रेयं फलभगवान् गुणव्यक्तिरियं देवी व्यञ्जको गुणभगवान् त्वं हि सर्वशरीरात्मा श्रीशरीरेन्द्रियाशया नामरूपे भगवती प्रत्ययस्तोपाश्रय यथा यवां त्रिलोकस्य वरदो परमेष्ठनो यथा तथा उत्तमश्लोको सन्तु सत्यमाशुष यत्यविष्टुवरदं श्रीनिवासं श्रिया सह तन्निःसार्योपहरणं दत्त्वा च मनर्चयेत् ततः स्तुभितस्तोत्रेण भक्तिब्रह्मे चेतसा यज्ञोचिष्टमवघ्नाय पुनरभ्यर्चयेत् हरिं
पतिं च परया भक्त्या महापुरुषे सा प्रियेस्तेरूपनमेत प्रेमशील स्वयं पति बिभ्रिया सर्वकर्माणि पत्न्या उच्चावचानि च कृतमेकतरेणापि दम्पत्योरभयोरपि पत्न्यां कुर्यात् नरयायां पतिरेतत्समाहिता कृष्णर्वतमिदं बिभ्रन्नभिहन्यान् कथञ्चन बिभ्रान् स्त्रियो वीरवती स्रग्गन्धबलिमण्डने अर्चेदहरैर्भक्त्या देवं नियमास्ततः उद्वाश्यदेवं स्वेधाम्नि तन्निवेदितमग्रतः अद्यादात्मविशुद्ध्यर्थं सर्वकामर्ध्वै तथा एतेन पूजाविधिनामासान् द्वादशायनं नीत्वाधोपचरेत्साध्वी कार्तिकेचरमेहनी स्वभूते उपस्पृश्य कृष्णमभ्यर्च्य पूर्वत् पयश्रुतेन जुह्याचरणासहस्रपसा पाकयज्ञविधानेन द्वादशे बाहुतिपति आश्रस्रसादाय द्विजैः प्रीते समीरिताः प्रणम्य श्रसा भक्त्या वञ्जिततनुज्ञा आचार्यमकृतः कृत्वा भाग्यतः स बन्धुभिः दद्यात्पत्ने च रोषेशं स्वप्रजस्त्वं ससौभवम् एतच्चरित्वा विधिवत् व्रतं विभोरभिप्सदार्थं लभते पमान्य स्त्रीत्वे तदास्थाय लभेत सौभगं श्रियां प्रजां जीवपतिं यशोगृहं कन्या च वन्देत समग्रलक्षणं वरं त्ववीरा यदकल्पशागतिं मृतप्रजा जीवसुताधनेश्वरी सदुर्भगात् स्वभगारूपमक्रियं वन्देत विरूपा विरुजा विमुच्यते आमयाविन्द्रियकल्पदेहम् एतत्पठन्यभ्युदये च कर्म पिणन्तप्ते पितृदेवतानां तुष्टा प्रयच्छन्ति समस्तकामान् होमावसाने यदवक्श्रीहरिश्चराजनमरन्मरतां जन्मपुण्यं दते व्रतं चावेदं महत्ते यजश्रीमद्भागवते महापुराणे वैयासख्यामष्टादशसहस्रं पारमसंहितायां षष्ठस्कन्धे पुंसवनप्रकथनं नाम एकोनविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर सङ्कल्पास्तस्य सद्यन्ति स याति परमां गतिम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वांगे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि अस्ति स्वस्तरुणीकराग्रविगलत्कल्पप्रसूनाप्लुतं वस्तु प्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलं स्रस्तस्रस्तनिबद्धनी विविलसद्गोपी सहस्रावृतं हस्तन्यस्तनतापवर्गमखिलोदारं किशोराकृति। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं सप्तमस्कन्धः प्रथमोऽध्यायः। राजोवाच समः प्रिय सुहृद्ब्रह्मन् भूतानां भगवान् स्वयं इन्द्रस्यार्ति कथं दैत्यानवधीद्विषमो यथा नयस्यार्थः सुरगणैः साक्षात् निःश्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नोद्वेगश्चागुणस्य हि यदीनः सुमहाभाग नारायणगुणान् प्रति संशयः सुमहान् जातस्तत्तद्भावांश्चेत्तुमर्हति। श्रीशुकवाच साधु पृष्टं महाराज हरेश्चरितमद्भुतं यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरे कथां। निर्गुणोऽपि अजोऽव्यक्तो भगवान् प्रकृते परः स्वमायागुणमाविश्य बाध्यबाधकतां गतः। सत्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः न तेषां युगपद्राजन्लास उल्लास एव वा। जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान् तमसो यक्षरक्षांसि तत्कालानुगृणो भजत्। ज्योतिरादिर्वा भाति सङ्गातान्न विविच्यते विदन्त्यात्मानमात्मस्त्वं मथित्वा कवयोऽन्ततः। यदा ससृक्षुपुर आत्मनः परो रज सृजत्येषु पृथक् स्वमाया सत्त्वं वचत्रासुरिरंसुरीश्वरः सैष्यमाणस्तम ईरयत्यसौ कालं चरन्तं सृजति साश्रयं प्रधानपं यां नरदेव सत्यकृत् स एष राजन्नपि काल ईशिता। सत्त्वं सुरानेकमिवेधयस्ततः तत्प्रत्यनीकान् सुरान् सुरप्रियो रजस्तमस्कान् प्रमिणोत्युरुश्रवा। अत्रैवोदाहतः पूर्वमितिहाससुरर्षिणा प्रीत्या महाक्रतो राजन् पृच्छते जातशत्रवे। दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतो वासुदेवे भगवती सायुज्यं चेदि भूभुजः। तत्रासीनं सुरऋषिं राजा पाण्डुसुतः कृतौ पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदम्।
यतश्रोवाच अहो अत्यद्भुतं येतरदुर्लभैकान्तिकानामपि वासुदेवे परितत्त्वे प्राप्तिश्च यद्यस्य विद्विषः एतद्वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दयावेनो द्विजैस्तमसि पातितः दमघोषसतः पाप आरभ्य कलभाषणात् सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रस्य दुर्मतिः शपथोरसकृद्विष्णुं यद्ब्रह्म परमव्ययं श्रुत्रो न जातो जिह्वायां नान्यं विविशतस्तमः कथं तस्मै भगवती दुर्वग्राहधामनि पश्यतां लोक सर्वलोकानां लयमीयतुरञ्जसा एतद्भ्राम्यति मे बुद्धिर्दीपारचिर्वायुना ब्रूहे अद्भुततमं भगवानस्तत्र कारणं श्रीशुकवाच राज्ञस्तद्वचाकर्ण्य नारदो भगवान् ऋषिः तुष्टमाह समाभाष्य शृण्वत्यात्स सदः कथा नारदवाच निन्दनस्तव सत्कार अन्यकारार्थं कलेवरं प्रधानपर्योराजन्न विवेकेन कल्पितं हिंसा तदभिमानेन दण्डवा पारुष्योर्यथा वैषम्यमिह भूतानां ममाहमिति पार्थिव यन्निबद्धोऽभिमानोऽयं तद्वधात् प्राणिनां वधः तथा न यस्य कैवल्याद् अभिमानोऽखिलात्मनः परस्योदमकर्तुर्हि हिंसा केनास्य कल्पते तस्माद् वैरानुबन्धेन निर्विरेण भयेन वा स्नेहात् कामेन वा यञ्जात् कथञ्चन्नेक्षते पृथक् यथा वैरानुबन्धेन मर्त्यस्तन्मयताभियात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः पेशस्कृतारुद्धः कुड्यायां तमनुस्मरन् संरम्भभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवती माया मनुज ईश्वरे वैरेण पूतपाप्मानस्तमापुरनुचिन्तया कामाद्वेषाद्भयात् स्नेहाद् यथा भक्तेश्वरे मनः आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः गोप्यः कामाद्भयात् कंसो द्वेषात् चैद्यादयो नृपा सम्बन्धात् वृष्णेः स्नेहाद् यूयं भक्त्या वयं विभो कथमोऽपि न बेनः स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनापि पायेन मनः कृष्णेन वेशयेत् मातृस्वशय्यवश्येद्योदन्तवक्रश्च पाण्डव पार्षदप्रवरो विष्णुर्विप्रशापात्पदाच्युतो युधिष्ठिरवाच कीदृशः कश्यपा शापो हरिदासाभिमर्शिनः अश्रद्धि अवाभाति हरेरेकान्तनां भवः देहेन्द्रियासुरीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्धम् एतदाख्यातुमर्हसि नारदवाच एकदा ब्रह्मणः पुत्रा विष्णुर्लोकं यदर्च्छया सनन्दानादयो जग्मर्शरन्तो भुवनत्रयम् पंचषड्डायनार्भावः पूर्वेषामपि पूर्वजा दिग्वासस शिशून्मत्वाद्वास्तो तान् प्रत्यषेधिताम् आशपन् कुपिताय एवं युवां वासं न चार्हत रजस्तमोभ्यां रहिते पादमूले मदद्विषः पापिष्ठामासुरीं योनिं बालिशो ये तमाश्रुतः एवं सप्तो स्वभवनान् पतन्तौ ते कृपालुभिः प्रोक्तौ पुनर्जन्मभिर्वां त्रिभिर्लोकाय कल्पतां जज्ञाते तोदिते स्वपुत्रो दैत्यदानववन्दितो हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षो नुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षोधरोद्धारे बिभ्रता स्वकरं बभूव हिरण्यकशिपो पुत्रं प्रह्लादं केशवप्रियं जघान्सुराकरोन्नानायातना मृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनं भगवत्तेजसा स्पृष्टं नाशक्नोद्दन्धो मध्यमयि ततस्थो राक्षसो जातो केशिन्यां विस्रवः सुतौ रावणः कुम्भकर्णश्च सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा निहनत्सापमुक्तये रामवीर्यं श्रोष्य चित्तं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियो जातो मातृस्वस्त्रात्मजो तव अधुना शापनिर्मुक्तो कृष्णचक्रहताङ्घसौ वैरानुबन्धतीव्रेण ध्यानेन चतुसात्मतां नीतौ पुनर्हरेष्पार्श्वं जग्मतुर्विष्णुपार्षदो युधिष्ठिरोवाच विद्वेषो दयिते पुत्रे कथमासीन्महात्मनि ब्रूहि मे भगवन्येन प्रह्लादस्य चतात्मना श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितोपक्रमे प्रथमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।